ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः। ॐ देवताभ्यः
पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहाय स्वादाय नित्यमेव नमो नमः।